श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डं द्विपञ्चाशः सर्गः। रामलक्ष्मणयोः स्वहरणवृत्तनिवेदनावधि प्राणधारणवरेण योजयन्ती वैदेही यावत् स्वकरेण तदङ्गं परामृशति तावद्दार रावणमेत्य ताम् अपहृत्य ययो रावण विनिंद्य मृगपक्षिणः परिदेवयन्ते। रावण रावणगा गीत वेग वेग सीताधृतहारनूपुर द्याभरणानि धरणो प्रापतन् तमल्पजीवितं गृध्रं स्फुरन्तं राक्षसाधिपः ददर्श भूमौ पतितं समीपे राघवाश्रमात्। सातु नारा ताराधिपमुखी रावणेन निरीक्षतम् गृध्रराजं विनिहतम् विललापसु दुःखिता आलिंग्य गृध्रं निहतम् रावणेन बलीयसा विललापसु दुःखार्ता सीता शशिनिभानना निमित्तं लक्षणं स्वप्नं शकुनीश्वरदर्शनम् अवश्यं सुखदुःखेषु नराणां परिदृश्यते। ननूनं राम जानासि महद्वयसनमात्मनः दावन्ति नूनं काकुत्स्थ मदर्थं मृगपक्षिणः अयं हि कृपयो कृपया राम मां त्रातुमिह संगतः शेते विनिहतो भूमौ मम भाग्याद्विहं दिवंगतः मम भाग्यात् विहंगमः त्राहि मामद्य काकुत्स्थ लक्ष्मणेति वरांगना सुसंत्रस्ता समाक्रंदन् शृण्वतां तु यथान्तिके तां क्लिष्टमाल्याभरणां विलपन्ति मनाथवत् अभ्यदावत वैदेही रावणो राक्षसाधिपः तां लतामिव तेष्टन्तीं आलिङ्गन्तीं महाद्रुमान् मुञ्च मुञ्चेति बहुशः प्रापतां राक्षसाधिपः क्रोशन्तीं राम रामेति रामेण रहितां वने जीवितान्दायकेशेषु जग्राहान्तकसन्निभः प्रदर्शितायां वैदेह्यां बभूव सचराचरं जगत्सर्वमयार्थं तमसान्धेन संवृतम् नवापि मारुतस्तत्र निष्प्रभो भूद्दिवाकरः दृष्ट्वा सीतां परामृष्टां देवो दिव्येन चक्षुषा कृतं कार्यमिति श्रीमान् व्याजहार पितामहः प्रहृष्टा व्यतिताश्चासन् सर्वे ते परमर्षयः दृष्ट्वा सीतां परामृष्टां दण्डकारण्यवासिनः रावणस्य विनाशं च प्राप्तं बुद्ध्वा यदृच्छयां सतुतां राम राम रुदतीं लक्ष्मणेति च जगामादाय चाकाशं रावणो राक्षसेश्वरः तप्ता भरणवर्णाङ्गी पीतकौशेयवासिनी रराजराजपुत्री तु विद्युत्सौदामनी यथा उद्भूतेन च वस्त्रेण तस्याः पीतेन रावणः अधिकं परिबभ्राज गिरिर्दीप्त इवाग्निनां तस्याः परमकल्याण्यास्ताम्राणि सुरभीणि च पद्मपत्राणि वैदेह्याभ्यकीर्यन्त रावणम् तस्याः कौशेयमुद्धूतम् आकाशो कमकप्रभम् बभौ चादित्य रागेण ताम्रभ्रमिवाप्तपे तस्यास्तद्विमलं वक्त्रम् आकाशे रावणाङ्गगम् नरराज विना रामं विना विनालमिव
पंकजं बभूव जलदं नीलं भित्वा चंद्रयोदितः सुललाटं सुकेशान्तं पद्मगर्भाभ्रणं मव्रणं शुक्लै सुविमलैर्दन्तै प्रभावद्भिरलङ्कृतं तस्या सुनयनं वक्तं वक्त्रम् आकाशो आकाशे रावणाङ्गगम् रुदितं व्यपम मृष्टास्त्रं चंद्रवत् प्रियदर्शनं सुनासं चारुतां रोष्ठं आकाशे हाटकप्रभं राक्षसेन्द्रसमाधूतं तस्यास्तद्वदनं शुभं शुशुभेन विना रामं दिवा चन्द्रयुवोदितः साहेम वर्णानीलाङ्गं मैथिली रामसाधिपं शुशुभे काञ्चनी काञ्ची नीलं गजमिवाश्रिता स पद्मपीता हेमाभा रावणं जनकात्मजा विद्युद्धन धनमिवाविश्य शुशुभे तप्त भृपना तस्या भूषण घोषेण वैदेह्य राक्षसेश्वरः बभूव विमलो नीलः सघोषैव तोयदः उत्तमाङ्गत्युता तस्या पुष्पवृष्टिसमन्ततः सीताया ह्यमानायाः पपात धरणीतले सा तु रावणवेगेन पुष्पवृष्टिसमन्ततः समाधूता दशग्रीवं पुनेरेवाभ्यवर्तत अभ्यवर्तत पुष्पाणां धारा वैश्रवणानुजं नक्षत्रमाला विमला मेरुं नमामि ओत्तमं चरणानूपुरं भ्रष्टं वैदेह्यरत्नभूषितं विद्युन्मण्डलसङ्काशं पपातधरणीतले तरुप्रवालरक्ता सा नीलाङ्गं राक्षसेश्वरं प्रशोभयत वैदेही गजं कक्षेव काञ्चनी तां महोल्कामिकामिवाकाशे दीप्यमानां स्वतेजसा जहाराकाशमाविश्य सीतां वैश्रवणानुजः तस्यास्तान्यग्रीवर्णानि तान्यग्निवर्णानि भूषणानि महीतले सघोषान्यवति अवशीर्यन्त क्षीणास्तारा इवाम्बरात् तस्यास्तनान्तराङ्गुष्टो हारस्तारादिपु पद्युतिः वैदेह्या निपतन् भाति गङ्गेव गगनच्युताम् उत्पातवाताभिरता नानाद्विजगणायुताः मा भैरिति विधूताग्रा व्याजगृह्रिव पादपाः नलिन्यो ध्वस्तकमलास्त्रस्तमीनल मीनजलेचराः सखीमिव गतोत्साहां शोचन्तीव स्म मैथिलीं समन्तादभिसम्पत्य सिंहव्याघ्रमृगाद्विजाः अन्वधावंस्तदा रोषात् सीताच्छायानुगामिनः जल्प्रपादास् श्रमुकाः शृङ्गैरुच्छितबाहुभिः सीतायां ह्रियमाणायां विकोशन्तीव पर्वताः ह्रियमाणां तु वैदेहीं दृष्ट्वा दीनो दिवाकरः प्रविद्वस्तत् प्रभवः श्रीमानासीत् पाण्डुरमण्डलः नास्ति धर्मः कुतः सत्यम् नार्जनं नानृशां सता यत्र रामस्य वैदेही सीतां हरति रावणः इति भूतानि सर्वाणि गणेशः पर्य देवयन् वित्रस्त
मुक्तकादीनमुखा रुरुदुर्मृगपोक्तकाः उद्वीक्षोद्वीक्ष नयनैर्भयादिव विलक्षणैः सुप्रवोपितगात्राश्च बभूवर्वन देवताः विक्रोशन्तीं दृढं सीतां दृष्ट्वा दुःखं तथा गतां तां तु लक्ष्मण रामेति क्रोशन्तीं मधुरस्वराम् अवेक्षमानां बहुशो वैदेहीं धरणीतलम् समाता कुलकेशां तां विप्रमृष्ट विशेषकां जहारात्मविनाशाय दशग्रीवो मनस्विनीं ततस्तु सा चारुदधि शुचिमता निर्विनाकृता बन्धुजनेन मैथिली उपश्यति राघवलक्ष्मणावुभौ विवर्णवक्त्रा भयभारपीडिता इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे द्विपञ्चाशः सर्गः।